नक्षत्रं तत्पट्कुर्वेदोपभृशं यदा वै सूर्य उदेति अथ नक्षत्रं नयति यावत् तत्र सौर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वेद कार्ये स्यात् पुण्याः एव कुरुते पुण्याः इन्द्रबुद्धस्तवाः दिनपोषाक्षवेदाः अस्ति नस्ताक्षरिष्टनेमिः अस्ति न बृहस्पतिर्दधातो स्वस्ते सत्यामित्रं देवं मित्रधेयन्नोस्तो नोरात् अभिषामर्थयन्तः सञ्जीवेम शरदस्य वीराः कर्मरध्यता स्तो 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 प्रियतां भगवान् श्रीवल्लभन्यः कारिशं वाजिनः सुरभिनामुखाकरद्रणः योगुंशितारिशत आपोहिष्ठामयोपमस्तान ऊर्जेदधातन महेरणाय जुक्षसे योगजुवदमोरसस्तस्य भाजयते हनः श्रुतेर्ममातरः तस्मारङ्गमामभोजस्य क्षयाय जन्मधा आपो जनयधातनः हिरण्यवर्णाश्रयः पावकाजासु जातः कश्यपो स्विन्द्रः अग्निजागर्भन्धरे विरोपास्तानापश्यग्रस्यो नाभवन्तो यासा कुम्भा च वरुणो जातमध्ये स्यान्ते अभवश्चञ्जनानाम् अधश्रुतश्रुयो यापावकास्तानापश्यग्रस्यो नाभवन्तो यासान् देवादिविगन्वन्ति भक्षय्यान्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोऽन्तन्तु शुक्रास्तानापश्यग्रस्यो नाभवन्तो शिवेन माचक्षुषा पश्यता पश्यवया तनुवापस्पृशदत्वजं मे अर्वागुम् अग्नेगुम् नप्सुतो हवे भौमिवच्चोपलमोचो निधत्ता अपमानस्ववर्जनः पवित्रेण विचर्षणिः यः पोता सुपुनातुमा पुनन्तमा देवजनाः पुनन्तमनपोधिया पुनन्त विश्व आयवः जातवेदः पवित्रवद पवित्रेण पुनाहिमा शुक्रेण देवदीप्यते अग्ने क्रत्वा क्रतूगुं रणो यत्ते पवित्रमर्चिषि अग्ने विदुतमन्तरा ब्रह्मतेन पुनीमहे भाभ्यां देवसवितः पवित्रेण सुवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै भव्ये सर्वो वेदवृद्धाः अयामदन्तस्तथमाद्येषो वयज्ञस्यामपतयोरजीनां वैश्वानरो रत्नभिर्मा पुनातो पादप्राणेन शिरोमयो भोः या वा पृथिवीमयसापयोभिः तदापरि यज्ञजे मा पुनीतां बृहद्भिर्विदस्त्रिभिः परिषक्षयते वमन्मभिः अग्ने दक्षये पुनाहिमा येन देवा पुनता येनापो दिव्यङ्कषः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पापमानी रथयति शिवे सम्भृतगुम्प्रसं सर्वगुं सपोतमज्ञाति हृदं मातरिश्वना पापमानीर्योऽध्येति ऋषभे सम्भृतगुम्प्रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मथोदकं पावमाने स्वस्तेनेः दुघाहि वयस्पतिः ऋषभे सम्भृतोर्सः ब्राह्मणे समृतकं हितं पावमानेर्दिशन्तु नः मल्लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समावृताः पावमाने स्वस्तिजनेः दुघाहि कृतश्रुतः ऋषभे सम्भृतोर्सः ब्राह्मणे समृतकं हितं यक्षान्त्राक्षमानाभयहराभवामूर्तिभेदाः रुद्राश्रीरुद्रप्रकटितविभवान् प्रयच्छन्त्योख्यां सञ्जमे मयत्तमे प्रियञ्जमे कामच्चमे कामच्चमे दोमनसच्चमे भद्रञ्चमे ज्ञेयञ्चमे वज्रञ्चमे निषञ्चमे भगञ्चमे द्रविणञ्चमे घण्टाचमे क्षेमञ्चमे सुदिच्चमे विश्वञ्चमे महञ्चमे सन्दिग्धमे ज्ञात्वञ्चमे सोर्चमे सोर्चमे शीरञ्चमे लयञ्चमे हृदञ्चमे मृदञ्चमे यक्ष्मञ्चमे नामयञ्चमे जीवादिश्चमे दीर्घायुक्तञ्चमे मित्रञ्चमे गंचमे शेरंचमे सुशाचमे सुदिनंचमे ओम शांति शांति शांति। ओम नमो भगवते रुद्राय नमस्ते रुद्रमण्यमरुदातैषवे नमः नमस्ते अस्तुधन्वने बाहुभ्यां तते नमः यातैषज्यपदमाजपं बभोवते धनः शिवाशरव्याजातपतजानो रुद्रमृडया याते रुद्रशिवा तनोर्घोरापापकाशिनी जानस्तनुभाषन्तमजा गिरिशन्ताभिजाकृषेः यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुर्वाहिगुंसे पुरुषं जगत् शिवेनमजुधात्मा गिरिशाच्छापदामसि यथा न सर्वमेज्जगदयक्ष्मगां सुमनासत् अध्यवोचितभिभक्ता प्रथमो दैव्याभिषके
महेगच्छु सर्वाद्यं भजन् सर्वाद्यजातु धान्यः असो यस्ताम्र अर्णोतमभ्रस्समङ्गलः जय जय माकुं रुद्राभिता दीक्षास्तुतास्तः तुषा वैशाखुं हेड ईमहे असो यां सर्पतिरेलग्रीवो विलोहितः उदैनं गोपादृशन्दृशन्नुदहाद्यः उदैनं विद्वा भूतानि सुदृष्टा मृडयातिनः नमोस्तनेलग्रीवाय सहस्राक्षाय मेषुषे जयशेभ्यः पशूनां पतये नमो नमः तस्मिञ्जराजद्विषीमते मधीना पतये नमो नमो बभ्रुजाय विव्याधिने अन्नाना पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राजातदाविने क्षेत्राणां पतये नमो नमः दूताया हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे पारिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो उच्चैर्घोषाय वृन्दयते मत्तीनां पतये नमो नमः कृत्स्नवीताय धां सत्मनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः खगुभाय निशङ्किणे सेनानां पतये सुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो जैनवे परिचरायारण्यानां पतये नमो नमः सुगामिभ्यो जिघातुं तद्भ्यो कृष्णतां नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमो ज्ञेशने गिरिजराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वामिभ्यः नमो नमः आतङ्वानेभ्यः प्रतिदधानेभ्यः नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च नमो नमो च विद्याभ्यश्च नमो नमः आसीनेभ्यश्च यानेभ्यश्च नमो नमः स्वमद्भ्यो जाग्रद्भ्यश्च नमो नमः धावद्भ्यश्च नमो नमः सभाभ्यश्च सभापतिभ्यश्च नमो अश्वेभ्यो अश्वपतिभ्यश्च नमः महाव्याधिनेभ्यो विविध्यन्तेभ्यश्च प्रपद्येऽस्तु भगवः यात्ते सहस्रकं हेतयोऽन्यवत्मन्यवबन्धुताः सहस्राणि सहस्रधा बाहुवास्तव हेतयः तासामीशानो भगवः पराजीनां साक्षि सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषां सहस्रयोजने धन्वानि जन्मसि आत्मन्महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाञ्चिगन्धा सर्वाधाक्षमाधनाः नीलग्रीवाञ्चिगन्धादिवगं रुद्रावच्युताः ये वृक्षे तस्मिञ्जरा नीलग्रीवाविलोहिताः एं मगञ्जदामहे सुगन्धिं वद्यवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीजमामृतात् सुजाशते मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजे वाजच्च मे प्रसवच्च मे प्रयदिच्च मे प्रसिदिच्च मे धीदिच्च मे कृदच्च मे परच्च मे वागच्च मे गावच्च मे तुदिच्च मे ज्योतिच्च मे सुवच्च मे प्राणच्च मे पानच्च मे प्राणच्च मे रच्च मे चित्तञ्च मे आधीनञ्च मे नाच्च मे मनच्च मे चक्षुश्च मे गात्रञ्च मे दक्षश्च मे बलञ्च मे वाजच्च मे दहच्च मे आयुश्च मे धराच मे आत्माच मे धनाच्च मे शर्मच मे वर्मच मे अङ्गानि च मे स्थानि च मे रागं च मे शरीराणि च मे ओम शांति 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 नमो भगवते रुद्राय नमस्ते रुद्रमण्यवतो दैशवे नमः नमस्ते तन्वने बाहुभ्यां सुते नमः या दैश शिवतमायुवं बभवते धनुः वाशरभ्याजातपतजानो रुद्रमृडया या ते रुद्रशिवातनो रघोरापापकाशिनी तजानतनुवासन्तमजागरिसन्ताभिजागृषेः तामिशङ्गिरिसन्तः तेर्भर्जस्तवे युवाङ्गिरित्रताङ्कुरवाहिकं पुरुषं जगत् शिवेन वचसात्वागिरिशाच्छावदामसि दानतर्वमिज्जगदयक्ष्मकं तुमनासत अध्यवोचितुषभक्ता प्रथमो दैव्योऽभिषक अहेगच्छ सर्वाज्यं भजन् सर्वाज्जातु धान्यः असो यत्ताम्र अरुणोदबभ्रश्च मङ्गलः ये चैवाकं रुद्राभिदानिक्षुतातः तुषावयश हेडईमहे असौयाभिसर्पतिनीलग्रीवो विलोहितः तैनं गोपादृशन्नदृशन्नुदहार्यः तैनं विश्वा भूतानि दृष्टा मृडयातिनः नमोस्तनीलग्रीवाय सहस्राक्षाय मीढुजे अथोयत्वानो हन्तेभ्यो करन्नमः समञ्च धन्वनत्वभयोरात्मयोक्ष्यां यास्तुते हस्तैषवपराता भगवो वप वदच्युतनत्वकं सहस्राक्षुते जुधे विशेर्यहल्यानां मुखाशिवो न सुमना भव विश्यन्धनोक्कभर्तिनो विशल्यो बाणवागुं मुता
अनेशन्नस्य जव आभुरत्तनिशं भावते धनः यात्मान विपदत्वमयक्ष्मया परिभुजा अमस्ते अस्त्वायुधायानाद्वायुष्टमे उभाभ्यां तते नमः बाहुभ्यां तमधन्वने परिते धन्वन हेतरत्मान् प्रणक्तविश्वतः अथाय जुदेत्तवारे आत्मन्नुदे हिताम् नमो हिरण्यबाहवे नाट्यदिशाय पतये नमः क्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः तस्मिन् श्रीमदेवतीनां पतये नमो नमः भृताय व्याधिनेन्नाना नमो नमो हरिकेशाय पीतने भक्तानां पतये नमो नमः भवत्यः जगदां पतये नमो नमः रुद्राय सुदाविने रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रणे वानिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवत्तदाय औषधीनां पतये नमो नमो उच्चैर्घोषाय वन्दय देवतेनां पतये नमो नमः कृत्स्नवेदायुधां पतये नमः समस्तमानाय व्याधिनेन पतये नमो नमः कगुभाय शङ्किणे देनानां पतये नमो नमः शङ्किणाय जुतपदे तस्कराणां पतये वञ्चते परिवञ्चते ताजोनां पतये नमो नमः चैरवे परिजनायारण्यां नमो नमः सुगाभिभ्यो जिघागुं तद्भ्यामुन्नतां पतये नमो नमः जमद्भ्यो नञ्चरद्भ्यः प्रदन्तां पतये नमो नमः क्लेशनागिरिजनाय कुलञ्जानां पतये नमो नमः शमः आविभ्यज्जवो नमो नमः आसन्वानेभ्यः प्रदुधानेभ्यज्जवो नमः सुजभ्यज्जवो नमो नमः जभ्यो विद्यभ्यज्जवो नमः आसीनेभ्यज्जानेभ्यज्जवो नमो नमः जाग्रद्भ्यज्जवो नमो नमः सिद्धावद्भ्यज्जवो नमो नमः सभाभ्यसभापतिभ्यज्जवो नमः अभ्यभ्यास्पतिभ्यज्जवो नमः नमः व्याधिनेभ्यो विविध्यभ्यज्जवो नमो नमः गणाभ्यज्जगं हतेभ्यज्जवो नमः कृच्छेभ्यो कृच्छपतिभ्यज्जवो नमो नमः व्रातपतिभ्यज्जवो नमो नमः गणेभ्यो गणपतिभ्यज्जवो नमः विरोपेभ्यो विस्वरोपेभ्यज्जवो नमः महद्भ्याक्षुल्लकेभ्यज्जवो नमो नमः ऋषिभ्यो नमः भ्यार्थपतिभ्यज्जवो नमो नमः सेनाभ्यज्जवो नमो नमः क्षत्रुभ्यस्सङ्ग्रहे नमो नमः दक्षभ्योऽर्धकारेभ्यज्जवो नमो नमः कुलाल अर्मारेभ्यज्जवो नमो नमः पुञ्जिक्तेभ्यो नमो नमः सुगद्भ्यो धन्वगद्भ्यज्जवो नमो नमः मृगयोभ्यः वनेभ्यः नमः द्वभ्यज्जवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये नमो नीलग्रीवाय च श्रुतिगन्धाय च नमः कवर्तिने च व्युक्तये नमः सहस्राक्षाय च श्रुतधर्मणे च नमो विविष्टाय च नमो मीढुत्तमाय च सुमते च नमो हस्ताय च वामनाय च नमो नमो वृद्धाय च संवृद्धने च नमो अक्रियाय च प्रथमाय च नमः अशवे च चिराय च नमः श्रीभ्याय च नमः ओर्म्याय च वत्सन्याय च नमः स्वादस्याय दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पौर्वजाय च वरजाय च नमो मध्यमाय च नमो खण्डाय च बुद्ध्याय च नमः सोऽभ्याय च नमो याम्याय च क्षेम्याय च नमो पर्याय च खल्याय च नमः दोत्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः समाय च प्रदेशाय नमः आशुतेनाय च आशुरथाय च नमः शूराय च नमो वर्मिणे च वरोधने च नमो बिल्वने च वजने च नमः नमो दुन्दुभ्याय च नन्द्याय च नमो धिक्कवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो शङ्किने च विपदे च नमः तीक्ष्णे च नमः स्वायुषाय च उधर्मने च नमः स्मृत्याय च मध्याय च नमः कार्त्याय च दीप्याय च नमः चोत्याय च सरस्याय नमो नात्याय च विशन्ताय च नमः कोप्याय च भट्याय च नमो हर्त्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च दप्याय च नमो वास्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च नमः उग्राय च भीमाय च नमः अग्रेवधाय च नमः अग्रे च हनीय च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः शम्भवे च मयोभवे च नमः शङ्कराय नमः शिवाय च शिवधराय च नमः सेभ्याय च कोल्याय
नमः पार्याय च भार्याय च नमः प्रसरणाय च उत्तरणाय च नमः आचार्याय च लाद्याय च नमः चद्याय च भैन्याय च नमः जगत्याय च प्रभात्याय च नमः हिरण्याय च प्रमथ्याय च नमः शिलाय च नमः कवर्तनाय च बलत्याय च नमः गोध्याय च कृत्याय च नमः तद्याय च गेत्याय च नमः काट्याय च गप्परेद्धाय च नमः उदयाय च निवेद्याय च नमः पावं सभ्याय च रजस्याय च नमः शुष्याय च हरिद्याय च नमः लाभ्याय च लभ्याय च नमः पूर्व्याय च सौरभ्याय च नमः पर्ण्याय च पर्णहत्याय च नमः पुरमाणाय च भिक्मदाय च नमः आख्यदाय च प्रख्य नमः वक्रगेभ्यो देवानागं हृदयेभ्यो नमः विक्षेणकेभ्यो नमः विजन्मद्गेभ्यो नमः निरहदेभ्यो नमः मेवद्गेभ्यः त्राभ्यन्तरपदैत्रन्नेललोहिता येषां पुरुषाणामेषां पशूनां विद्युत्याय च नमः ईध्र्याय च दप्याय च नमो वात्याय च नमो वात्कव्याय च दास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्ग पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः शम्भवे च मयो भवे शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः नमः शस्याय च भैन्याय च नमः जगत्याय च प्रभात्याय च नमः हिरण्याय च प्रबध्याय च नमः कवर्तिनाय च पुलस्तये च नमो गोध्याय च गृह्याय च नमः तल्प्याय च नमः काट्याय च नमो उदयाय च निवेद्याय च नमः पाकुंसभ्याय च रजत्याय च नमः शुष्क्याय नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च वर्णसज्जा नमोपगुरमाणाय च भिक्ष्णदाय च नमः आख्यदाय च प्रख्यद नमो वक्तिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षेणक नमो विजन्मद्गेभ्यो नमः निरहदेभ्यो नमः मीवद्गेभ्यः दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारो किञ्चनाममत याते रुद्रशिवादना शिवा विश्वाः भेदते शिवा रुद्रस्य भेदते दयानो मृडजीवसे इमागं रुद्राय तपदकवर्तिने क्षयद्वीराय प्रभरामहे मदं यथा नश्चमदद्विपदे जुदत्पदे विश्वं भुक्तं रामे अस्मिन्ननातुरं ऋणानो रुद्रोदनो मयस्तुति क्षयद्वीराय नमसा विधेमते यच्छञ्चयाच्चमनुराजते पिता तव रुद्रप्रणीतो मानो महान्तमुदमानो अर्भकं मानो क्षन्तमुदमानो क्षतां मानो विधे पितरं मातरं प्रियामानस्तनुवा रुद्रनीरिदः मानत्वकेतनजय मानायुषमानो गोषुमानो अश्वेश्वरीर्षः वीरान् मानो रुद्रभामितो विधेर्हविक्मन्तो नमता विधेमते आरात्ते गोध्न उदपोरुषघ्ने क्षयद्वीराय तुं नमस्मेतेऽस्तु रक्षा च नोऽधिदेव प्रोच्यथा च न शर्म यच्छद्विवरहाः जहस्तुतङ्गत्तसदयुवानं मृगन्न भीमोपहत्वमुग्रां विडाचरित्रे रुद्रत्वानो हन्यन्ते आत्मन्निपपन्तु सेनाः हरिणो रुद्रस्य हेतुर्प्रणक्तुपरिद्वेषस्य धर्म इयं यजामहे सुगन्धिं वृक्षवर्धन उर्वारुकमिव बन्धनां मृत्योर्मुक्षे जमानुतात् शञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्च यशश्च मे भगश्च मे द्रविणञ्च मे जन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विद्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे श्रीरञ्च मे लयश्च मृदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवाश्च मे पंचमेन मित्रंच मे भयंच मे सुगंच मे सेनंच मे सुषाच मे सुदिनंच मे ओम शांति शांति शांति। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उत दैशवे नमः नमस्ते सुधन्वने बाहुभ्याम उदते नमः जातैशिवदमा शिवं बभोपते धनः शिवाशरव्याजातपदजानो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तजानस्तनुभाषन्तमजागिरिशन्ताभिजाकृषेः यामिषं गिरिशन्तहस्ते विभर्षस्तवे शिवाङ्गिरित्रतां कुर्वाहिपुंसे पुरुषं जगत् दिवे नवचसा त्वागिरिशाच्छावदामसि
यक्ष्मकान्तुमनासते अध्यवोचितधिभक्ता प्रथमो दैव्याभिषक अहे गच्छर्वाञ्चं भजन् सर्व आत्मजातु धान्यः असो यत्ताम्र अरुणोदबभृत्वमङ्गलः जयमागुं रुद्राभितो दुक्षोत्थिता सह तुषो वैशाखुं हेडयीमहे असो यापसर्पतिनीलग्रे भो विलोहितः तैनं गोपादृशन्नदृशन्नुदहाद्यः तैनं विश्वाभूतानिदृष्टामृडयातिनः नमोऽस्तु नीलग्रेवाय नमः शवाय च प्रदेशवाय च नमः आश्वेनाय दाशुरथाय च नमः चोराय दामभेन्दते च नमः भर्मिणाय च वरो नमः बिल्मिनाय च कवचनाय च नमः श्रुताय च सेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिन्नमे च प्रभृशाय च नमो दूताय च प्रहित नमो निशङ्किणे च शुभिमते च नमः तेष्णे च वत्स्याय च नमः काट्याय च नीप्याय च नमः स्तोत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च नमो वर्ष्याय च च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भि नमो अग्रे वधाय च दोरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षे हरिकेशेभ्यो नमः ताराय च नमः जम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवदराय च नमः तीर्थ्याय च कोल्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः दिव्याय च भे नमः दिगत्याय च प्रभाज्याय च नमः हिरण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्तिनाय च पुलत्तये च नमः गोध्याय च नमः तल्व्याय च केज्याय च नमः काट्याय च कपरेख्याय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजत्याय च नमः शुष्काय नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च वर्णशद्याय च नमः पुरमाना भिक्षते च नमः आख्यते च प्रख्यते च नमः भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमः नमामितिन्वद्गेभ्यो नमः निरहतेभ्यो नमः मीवद्गेभ्यः रामे अन्धदत्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा भैर्मा रोमो जनामद याते रुद्र शिवाधरा शिवा विद्वाह भेजति शिवा रुद्रस्य भेजति दजानामनि देवसे इमागं रुद्राय तमसे कवर्तिने क्षयद्वीराय प्रभरामहे मदे यथानज्ञमदाप्यपदे दुदात्पदे विप्पं बुद्धं ग्रामे अस्मन्नादुरां क्रीडानो रुद्रोदरो मयत्पथिक्षयद्वीराय नमसा विधेमते गच्छन्तयान्तमनुरायते पितान्तश्चामतमरुद्रप्रणीतौ मानो महान्तमतमानोर्भगं मानोक्षन्तमतमानोक्षतां मानावधे पितरं मातमातरं प्रियामानस्तनुवा रुद्ररीरिषः मानत्वकेतनये मान आयुषमानो गोषमानोऽत्वेषुरीर्जः वीरात्मानो रुद्रभामितोऽवधीरः विह्वन्तो नमतामिधेमते आराधवजधात्वागिरिषाच्छामदांसि प्रधानस्तर्वमित्यगते क्ष्मकान्तमनासते अध्यमोदधिभक्ता प्रथमो देव्याभिजगे हेगच्छर्वान् भयन् सर्वाः श्रेयाधान्यः सोऽयस्ताम्रोर्णोदमभृतमङ्गलः ये जयमागुरुद्राभिदोच्युद्धासास्त्रावै हेडयेमहे सोऽयाधर्मधनेलग्रे भाविलायतः तेन गोपादशन्दशन्दहार्यः तेनं विद्वाभूतानिदृष्टामृयातिनः मात्रेण श्रीवायुदात्साक्षात्पीठिते तथोलयक्षदत्तानोहन्तेभ्यकरणः प्रपञ्चधर्मत्वभयागात्रियोर्ज्यां काप्तिदेहस्तैषमपराधाभावः वदत्वरत्वगन्धहस्राङ्कृतेभ्ये शेर्यहल्यानात्मकार्पाणस्मरामः उच्यन्तरं कमन्दिराक्षरिकपारवामः अनेकं दत्तेन वापरस्तरशङ्करेः गादेः धर्मे दत्तमहस्ये भ्वामदेवनः यात्मानिक्षुदत्वमेक्षुयामरिभ्यः हस्ते स्वाधानानाय दत्तमे भाभ्यामदे नमः बाहुभ्यान्तर्धन्मने हृदे धन्मनो हेतरत्मान्मणत्वविश्वरः छायाद्रस्तवारे मनुधेः नमो हिरण्यवाहवे नाट्यक्षान्तपदये नमः हरिणेभक्तशौरापदये नमो नमस्तस्मिञ्जनाय हेमदेवभेदापदये नमो नमः प्रजाय विद्याधयान्नानापदये नमो नमः हरिणेशानापदये नमो नमः भुवस्तेः पदये नमो नमः रुद्रालयदाविने क्षेत्राणापदये नमो नमः
इंद्रियाय
देव्याय नमो वाद्याय रेभ्याय नमो वास्तव्याय नमः समायुध नमः सोमाय रुद्राय नमः ताम्राय नमः शंकाय नमः शपथयाय नमः उग्राय भीमाय नमः अग्रेवधाय नमः मंत्र धनेय नमः वृक्षाभ्याय नमः साराय नमः शंभवाय नमः शंकराय नमः शिवाय शिवधराय नमः देव्याय गोल्याय नमः पाद्याय भाग्याय नमः प्रतरणाय धोत्तरणाय नमः आधार्याय लाद्याय नमः जज्ञाय नमः नमस्ते गद्याय प्रभाज्याय नमः हिरण्याय प्रभाध्याय नमः गंधराय दक्षिणाय नमः कवर्धनाय बलत्याय नमः वाक्याय कृत्याय नमः तव्याय जगत्याय नमः काट्याय नमः रथयाय वैद्याय नमः पंचभ्याय जज्जाय नमः दुष्टाय हरित्याय नमः लाभ्याय नमः ऊर्व्याय दौर्व्याय नमः पर्ण्याय वर्णहत्याय नमः भगवानाय नमः खदाय नमः वक्रगाभ्यो देवानागो हृदयाभ्यो नमः क्षेणगाभ्यो नमः जन्मत्याभ्यो नमः आनरहदाय भ्यारमामि वद्गाभ्यः नीललोहिता एषां पुरजानां वेदां मधुरां राम एषां किञ्चनामपदे यातरुद्रजिवातराज्यवा विद्वाह भेदे जिवा रुद्रज्यभेदे नयानां देवते इमागुं रुद्राय दुदे कपुत्रे क्षयद्वीराय प्रभरामहे मदे प्रधानस्यमला पुष्पङ्ग्रामे अत्मन्नादुरां प्रधानारुद्रोद्रामे क्षयद्वीराय नमदां धेमदे छञ्जयाय कमलाय तमानोक्षदां मानव देवतरं मातरं प्रियामानः सर्वरुद्ररेरिषः मानः स्वकेन्द्र यमानाय आरात्ते भक्तोदमार जग्नेक्षे वाक्यदे तोक्षाज रातुदेव प्रोचिताज कर्मय छत्तुरः हतहेतुदंगत दजमान प्रगन्न भीमो मातुग्रहाय विद्यं जमात्रे भूदाजनाने जय पदाम दरक्षय लब्धाय पुरारे गुजरात जुगामंतान संगणाय एदानंद भोजागं दजार्त्राविद त्रेजानंद सुजाजने धन्मान अमारुद्र भ्राजं सेव्याय दरक्षय जय रामन नम्मादा वजं वस्ताभ्याज सगनाय प्रदेश देवशादे देवशाद्भास्ताभ्यां नमस्ते नामरे तुदे विश्वा एकदम भोजं वेदामे देवमेदामे गंधं वष्टवर्धनं प्रवार्गमे अंतरान रुद्रामक्षे समामृता गर्भाचमे वत्साचमे द्यवचमे द्यवेदमे द्यवाचमे द्यवहेदमे वंचाविचमे वंचावेदमे द्यवत्सचमे द्यवत्साचमे द्यवाचमे द्यवजो हेदमे वक्षवाचमे वक्षहेदमे वक्षाचमे वशाचमे द्यवचमे वेहचमे रण्वाय ध्यानोत्तमाय यज्ञेन कल्पदां प्राणो यज्ञेन कल्पदां बाणो यज्ञेन कल्पदां व्यानो कल्पदां दक्ष यज्ञेन कल्पदां विश्वात्म यज्ञेन कल्पदां मनो यज्ञेन कल्पदां मान यज्ञेन कल्पदां मान यज्ञेन कल्पदां यज्ञो यज्ञेन कल्पदां ओम शांति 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 ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवहतोदशमे नमः नमस्ते धन्मने बाहुभ्यां तुते नमः या दैशज्यवदमाज्वभवते धनः वाशरभ्याजानमतजानो रुद्रमणया या ते रुद्रहिमातनोर्घोरापापकाशिने यानत्नुवासन्तमजागृशन्ताभिजामिषेः यामिशङ्करिशन्तः ते विभद्यस्तमे दिवाङ्गिरत्मदाङ्कुरमाहगं थे पुरुषज्जगद व्यानमजतात्माङ्गिरिशाच्छामदांसि ध्यानन्तर्वमित्यगदक्षोणं धमनासद अभ्यमोदितवङ्गाः प्रमोदैक्योञ्चग हेगच्छधर्मान् जम्भयन्तर्माद्याधान्यः सोयत्ताम्रोन्नोतमभ्रस्तमन्त्रः गजयमागं रुद्राभिधाक्षस्तातः ज्योमेषागुंहेण विमहे सोऽयं सर्पतेन क्रेमाभिजायतः तैनं गोपादिषन्नहान्यः तैनं विश्वाभूतानजत्रामणयातिनः मात्रेण क्रेमायतः द्राक्षाय मेढ्ये अथोजयद्धत्तानोहन्तेभ्यो नमः मञ्जुधर्मरत्नोभयानाद्योर्जा तात्तदेहत्वशवपराधाभगवाप वदद्धनत्तमन्दहत्राक्षितेभ्ये शेर्यहल्यानाम्कायमानत्मना भव विच्छन्दनकवर्तनाभिर्योपाणमागुंता नेसन्नद्देशवाभरत्नशङ्गतिः यादेः द्रवेणन्तमहत्यां यात्मानविपत्वमेक्ष्मयाभिर्भुजां हत्ते त्वाय धानानादाधिष्ठमे भाभ्यां सुते नमो बाहुभ्यां तवधन्मने प्रजय धन्मना हेतरस्तान्मणक्तवित्रः ध्वजयुक्तमाने आत्मन्धेहं हत्तेयस्तु भगवन् विश्वे पराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि